अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। श्रीमहागणपतये नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीमहासरस्वत्यै नमः। वागर्ताविव सम्प्रक्तौ वागर्तप्रतिपत्तये। जगदः पितरौ वन्दे पार्वती परमेश्वरौ। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। लौहित्यनिर्जितजपा कुसुमानुरागां पाशां कुशौ धनुरिषूनपि धारयन्ती ताम्रेक्षणाम् अरुणमाल्यविशेषभूषां ताम्बूलपूरितमुखीं त्रिपुरां नमामि। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुध्यैनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी। दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्या प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपा अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणान् पाशं सृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमतितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः
कतिचन चिदानन्दलहरी मही मूलाधारे कमपि मणिपूरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चम् सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वाम् भूमिम् भुजगनिभमध्युष्टवलयम् स्वमात्मानम् कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलय त्रिरेखाभिः सार्धम् तव चरणकोणाः परिणताः त्वदीयम् सौन्दर्यम् तुहिनगिरिकन्ये तुलयितुम् कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकोत्सुक्यात् अमरललना यान्ति मनसा तपोभिद्दुष्प्रापामपि गिरिशसायुज्य पदवीम् नरं वर्षीयांसम् नयनविरसम् नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात्त्रुट्यत्काञ्च्यः विगलितदुकूला युवतयः क्षितौ 150 द्विसमधिकपञ्चाशदुदके हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 230 मनसि च 64 ये मयूखाः तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धाम् शशियुतजटाजूटमकुटाम् वरत्रासत्राण स्फटिकघुटिका पुस्तककराम् सकृन्नत्वा नत्वा कथमिव सताम् सन्निदधते मधुक्षीरद्राक्षा मधुरीणाः पणितयः कवीन्द्राणाम् चेतः कमलवनबालातपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराग्भिर्वाग्भिः विदधति सताम् रञ्जनममी सवित्रीभिर्वाचाम् शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वाम् सह जननि सञ्चिन्तयति यः सकर्ता काव्यानाम् भवति महताम् भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवम् सर्वामुर्वीम् अरुणिमनिमग्नाम् स्मरति यः भवन्त्यस्यत्र स्वध्वनहरिणशालीननयनाः सहोर्वश्यावश्याः कति न गीर्वाणगणिकाः
मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससध्यः संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगा किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लिष्टां दृष्ट्या सुखयति सुधा धारसिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः दधति परमाह्लादलहरीम् भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञाम् आलम्भ्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो द्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोतं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति दधदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्य क्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यक्ष्वेलं कबलितवतः कालकलना न शम्भो तन्मूलं तव जननिताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने
तव परिजनोक्तिः विजयते स्वदेहोद्भूताभिर्घृणिभिरणिमाध्याभिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यम् तस्य त्रिनयनसमृद्धिम् त्रिनयतो महासंवर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वा निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रम् ते तन्त्रम् क्षितितलमवातीतरदिदम् शिवशक्तिः कामः क्षितिरथरविश्रीतकिरणः स्मरोऽहं सशक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिसिभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्ता मणिगुणनिबद्धा क्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् नवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी त्ययमुभयसाधारणतया स्थितः सम्बन्धो वा समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभ्रिषे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलतपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम् अविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमान व्यवसिता ययो कान्त्या यान्त्याः शशिकिरणसारूप्यसरणेः विधून्तान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवेत् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वम् किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यर्पय इव तव स्वाधिष्ठाने उतवहमधिष्ठाय निरतं तमीडे संवर्तं
जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयार्द्रा या दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्ना भरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्याम् एताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्याम् जज्ञे जनकजननी मज्जगदिदम् गतैर्माणिक्यत्वम् गगनमणिभिः सान्द्रघटितम् किरीटम् ते हैमम् हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया छुरणशबलम् चन्द्रशकलम् धनुःशौनासीरम् किमिति न निबध्नाति धिषणा धुनोतु ध्वान्तम् न स्तुलितदलितेन्दीवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्बम् तव शिवे यदीयम् सौरभ्यम् सहजमुपलब्धुम् सुमनसो वसन्त्यस्मिन्मन्ये वलमथनवाटी विटपिना तनोतु क्षेमम् नस्तव वदन सौन्दर्यलहरी परीवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरम् प्रबलकबरी भारतिमिर द्विषाम् बृन्दैर्बन्दी कृतमिव नवीनार्ककिरणम् अरालैर्स्वाभाव्यात् अलिकलभसश्रीभिरलकैः परीतं ते वक्त्रम् परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्याम् मधुकररुचिभ्याम् धृतगुणम् धनुर्मन्ये सव्ये तरकरगृहीतम् रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहस्सूते सव्यम् तव नयनमर्कात्मकतया त्रियामाम् वामम् ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्भुजरुचिः समाधत्ते सन्ध्याम् दिवसनिशयोरन्तरचरी
विशाला कल्याणी स्फुटरुचिरयोध्याकुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवम् तत्तन्नाम व्यवहरणयोग्या विजयते कवीनाम् सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनम् किञ्चिदरुणम् शिवे शृङ्गारार्द्र तदितरजने कुत्सनपरा सरोषा गङ्गाया गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णम् गरुत इव पक्ष्माणि दधति पुराम्भेतुच्चित्त प्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोतंसकलिके तवा कर्णाकृष्ट स्मरशरविलासम् कलयतः विभक्तत्रैवर्ण्यम् व्यतिकरति लीलाञ्जनतया विभाति त्वन्नेत्र कृतयमिदमीशानदयिते पुनः स्रष्टुम् देवान् द्रुहिणहरिरुद्रानुपरतान् रजः सत्त्वम् बिभ्रतम इति गुणानाम् त्रयमिव पवित्रीकर्तुम् नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दस्योणो गङ्गा तपनतनयेति ध्रुवममुम् त्रयाणाम् तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्याम् प्रलयमुदयम् याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषा जातम् जगदिदमशेषम् प्रलयतः परित्रातुम् शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाशफरिकाः इयम् च श्रीर्बद्ध छदपुटकवाटम् कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्राघीयस्य करतलितनीलोत्पलरुचा दवीयाम् संदीनम् स्नपय कृपया मामपि शिवे अनेनायम् धन्यो भवति न च ते हानिरियता वने वा हर्मे वा समकरनिपातो हिमकरः अरालम् ते पाली युगलमगराजन्यतनये न केशा माधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो
दिशति शरसन्धानधिषणाम् स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रम् मन्ये तव मुखमिदम् मन्मथरथम् यमारुह्य द्रुह्यत्यवनिरथमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्याम् अविरलम् चमत्कारश्लाघा चलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहन्त्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासा बहिरपि समुक्ता मणिधरः प्रकृत्या रक्ताया तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यम् जनयतु फलम् विद्रुमलता न बिम्बम् तद्बिम्ब प्रतिफलनरागातरुणितम् तुलाम् अध्यारोढुम् कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालम् तव वदनचन्द्रस्य पिबता चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरीम् आम्लरुचयः पिबन्ति स्वच्छन्दम् निशि निशिभृशम् काञ्जिकधिया अविश्रान्तम् पत्योर्गुणगणकथाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् अपहृतशिरस्त्रैर्कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपदानम् पशुपतेः त्वयारब्धे वक्तुम् चलितशिरसा साधुवचने तदीयैर्माधुर्यैरफलपिततन्त्रीकलरवाम् निजाम् वीणावाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टम् तुहिनगिरिना वत्सलतया गिरीशेनोदस्तम् मुहुरधरपानाकुलतया करग्राह्यम् शम्भोः मुखमुकुरवृन्तम् गिरिसुते कथम् कारम् ब्रूमः तव चुबकमौपम्यरहितम् भुजाश्लेषा नित्यम् पुरदमयितुः कण्ठकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियम् स्वतः श्वेता काला गुरुबहुलजम्बालमलिना
मृणालीलालित्यं वहति यदधोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणै विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नाना विधमधुररागाकरभुवा त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः नखेभ्यः सम्त्रस्यन् प्रथममथनात् अन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् समं देवि स्कन्द द्विपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्नुतमुखं यदा लोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्भः परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि विरदवदनक्रौञ्चदलनौ वहत्यम्भस्तम्भे रमदनुजकुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिः कमलां हारलतिकां कुचा भोगो बिम्बाधररुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुरदमयितु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशु आस्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीय कवयिता हरक्रोधज्वाला वलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसीकृतसङ्गो मनसि जहा समुत्तस्तौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चि जननि तव यद्भाति सुधिया विमर्दातन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योम प्रविशदिवनाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं
किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकशनकैतृट्यत इव चिरं ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्थेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विध्यत् तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तवत्रातुं भङ्गात् अलमितिवलग्नं तनुभुवा त्रिधानद्धं देवी त्रिवलिलवली वल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बात् आच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च कवीन्द्राणां शुण्डान् कनककदली काण्डपटलीम् उभाभ्याम् ऊरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिग्ने जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते विशङ्गौ जङ्घेते विषमविशिखो बाढमकृत यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाघ्रच्छद्मानः सुरमकुटशाणैकनिशिताः श्रुतीनामूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोर्पाद्यं पातः पशुपतिजटा जूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडा मणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तम् यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमतवैलक्ष्यनमितम् ललाटे भर्तारम् चरणकमले ताडयति ते चिरादन्ताशल्यम् दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानी हन्तव्यम् हिमगिरिनिवासैकचतुरौ निशायां निद्राणम् निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रम् श्रियमतिसृजन्तौ समयिना सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदाधायन्यस्तम् दृशदि दयमानेन मनसा नखैर्नाकस्त्रीणाम्
करकमलसङ्कोचशशिभिः तरूणाम् दिव्यानाम् हसत इव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददता दरिद्रेभ्यो भद्रा श्रियमनिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी अमन्दम् सौन्दर्य प्रकरमकरन्दम् विकिरति तवास्मिन्मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलम् भवनकलहंसा न जहति अतस्तेषाम् शिक्षाम् सुभगमणिमञ्जीररणित छलात् आचक्षाणम् चरणकमलम् चारुचरिते गतास्ते मञ्चत्वम् द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानाम् भासाम् प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशाम् दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे भृशम् तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्रातुम् शम्भोर्जयति करुणा काचिदरुणा कलङ्ककस्तूरी रजनिकरबिम्बम् जलमयम् कलाभिः कर्पूरैर्मरकतकरण्डम् निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदम् रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनम् तव कृते पुरारातेरन्तर्पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानाम् असुलभा तथा हेते नीताः शतमखमुखा सिद्धिमतुलाम् तव द्वारोपान्तस्थितिभिरणिमाध्याभिरमराः कलत्रम् वैधात्रम् कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिकैरपि धनैः महादेवम् हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरा माहुर्देवीम् द्रुहिणगृहिणीम् आगमविदो हरे पत्नीम् पद्माम् हरसहचरीमद्रितनयाम् तुरीया कापि त्वम् दुरधिगमनिस्सीममहिमा महामाया विश्वम् भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसम् पिबेयम् विद्यार्थी तव चरणनिर्नेजलजलम् प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यम् शिथिलयति रम्येण वपुषा चिरम् जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यम् रसयति रसम् त्वद्भजनवान् प्रदीपज्वालाभिर्
दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचाम् स्तुतिरियम् इति आदिशंकर भगवत्पादकृत श्री सौन्दर्यलहरी सम्पूर्णम्।